पद्मनागाय। ओम पद्मार्य अष्टकुलनाग पत्नीभ्यो स्वाहा नाग पत्नीभ्यो। ओम अनन्तवासुविदैव तक्षकगरुडं तथा शङ्खगुलिकपद्मश्च महापद्माय ते नमः। अनन्तादि अष्टकुल नाग नागपत्नीभ्यो हवनाङ्ग कुसुमान्य समर्पयामि। ओम नमस्ते वास्तुपुरुष भुसज्जामि तथा प्रभु मद्गृहे धनधान्यादि समृद्धिं कुरु सर्वदा। ओम शिखिन्यादिका श्रीवासुदेवताभ्यो नमः, पुष्पाञ्जलिं समर्पयामि। ॐ विश्वकर्मणः हविषा तथार्मिणं प्रणमदियम्मः तस्मिन् विशासमनमन्द रमिदुविवहमिदधातरः। ॐ देवश्री विश्वकर्माय स्वाहाय विश्वकर्मणे। ॐ विश्वकर्माय स्वाहाय विश्वकर्माय। ॐ विश्वकर्माय स्वाहाय विश्वकर्माय। ॐ विश्वकर्माय स्वाहाय विश्वकर्माय। ॐ विश्वकर्माय स्वाहाय विश्वकर्माय। ॐ धरित्रीदेवी स्वाहाय धरित्रीदेवी। ॐ धरित्री।